नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वरिषया सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेदिमनुत्रयं कवचं देवतावासं सर्वसौभाग्यदायकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकं शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करिः सदा स्निग्धकण्ठश्च मे कण्ठं भुजो पातु महाभुजः स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु इमभ्राता कुक्षिं पात्वशितस्ततः नाभिगृहपतिः पातु मन्दः पातु कटिं तथा ऊरु यमान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेत् सूर्यसुतश्च मे कवचं शनिदेवस्य यः पठेत् प्रियतः शुचिः न तस्य जायते पीडा प्रीतो भवति सूर्यजः बेजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थानगतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते बेजन्मद्वितीयगे कवचं पठ्यतो नित्यं न पीडा जायते क्वचित् एतेत् कवचं दिव्यं शौर्यर्यन्निमित्तं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। हरि ओं शनिदेवाय नमः।